वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गणनाथ सरस्वती रविशुक्रो बृहस्पतिः पंचैतान् संस्मरेन् नित्यं वेदवाणी प्रवृत्तये। आपादमूर्ध्निपर्यन्तां गुरूणाम् आकृतिं स्मरेत् सर्वविघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। नमो नमः। संत समागम पेज द्वारा आयोजितम् इदं व्याख्यानं विषयः संस्कृतेः संरक्षणार्थं संस्कृतम्। अयि मान्याः श्रोतारः, सत्स्वरूपेभ्यः सर्वेभ्यः सादरं सविनयं प्रणमामि। अद्य मम भाग्यं यत् मम प्रियछन्दः संस्कृतभाषायाः वाचनं, लेखनं, श्रवणम् अनेन एव मार्गेण अद्य तावत् इदं व्याख्यानम् आयोजितम्। अहं मन्ये भाविनी श्रावणपूर्णिमायां रक्षाबन्धनं, संस्कृतदिवसः इत्यादयः समारोहाः अस्मिन् सप्ताहे भवन्ति सर्वत्र। अस्मिन्नेव दिने नूतनयज्ञोपवीतधारणविधिः अपि सम्पाद्यते ऋषिभिः। भ्रातृहस्ते रक्षाकङ्कणं बद्ध्वा श्रीकृष्णेन यथा द्रौपद्याः आपत्काले पातिव्रत्यं रक्षितं, तथैव ममापि हे बन्धो संकटकाले सदा सर्वदा मम प्राणरक्षणे सिद्धो भव इति प्रार्थयति भ्रातरं भगिनी। एवं स्त्रीरक्षणं धर्मे च अर्थे च कामे च कर्तव्यं, तदेव संस्कृतिरक्षणं भवति। यज्ञोपवीतधारणेन, गायत्रीमन्त्रजपाधिकारेण, गायत्रीजपाराधनेन, सूर्यतेजप्रभावेण आत्मरक्षा अपि भवति। एतदपि ब्राह्मम् अस्त्रम् आत्मनः ब्रह्मकर्मणः संरक्षणे साहाय्यं भवति। अनेन अपि सर्वेषाम् अविरोधेन ब्रह्मकर्मसमारभे एतदपि संस्कृतिरक्षणे महत्त्वं प्रतिपादयति। ततः अवशिष्टं संस्कृतं। संस्कृतिरक्षणे संस्कृतस्य कियत् उत्तरदायित्वम् इति विषयमधिकृत्य अद्य वयं चिन्तयामः। अत्र संस्कृतिर्नाम भारतीया वैदिकी संस्कृतिः सूच्यते। भारतीय वाङ्मयेषु वैदिकी संस्कृतभाषा, लौकिकी संस्कृतभाषा इति द्विविधा अस्ति। वैदिकी संस्कृतभाषा आर्षरूपा, नाम ऋषिप्रणीता। तस्यामेव वैदिककाले वैदिकभाषायाम् आचार, विचार, उच्चार, संस्काररूपा ऋषिसंस्कृतिः प्रधाना अस्ति। सा अपि संस्कृतभाषा आसीत्। ततश्च वेदवाङ्मय
उपनिषद, ब्राह्मण, आरण्यक, षट्शास्त्राणि, उपांगसहितानि, स्मृतिवाङ्मयानि लौकिकसंस्कृतभाषायाम् उपलभ्यन्ते। एतादृशी आचारविचारसंस्काररूपा संस्कृतिः भारतीय जीवनस्य उपजीविका प्राणसञ्जीवनी अस्ति। तस्याः शुद्धाचरणेन अर्थात सदाचारेण निष्ठया च आत्मबलं प्राप्तव्यम् अस्माभिः। तेन एव तस्याः संरक्षणं कर्तुं शक्यते। उक्तञ्च शास्त्रे नायमात्मा बलहीनेन लभ्यः रक्षः वा तपसा ब्रह्मचर्येण योगबलेन प्राणायामेन वा ऋषयः काम क्रोध मद मत्सरादि षड्रिपून् पराजित्य चिरजीविनः अभवन्। तथैव बाह्योपाधीन् भौतिकादीन् शत्रूनपि ते ऋषयः एव स्वतपसा त्यागेन तान् शत्रून् जेतुं समर्थाः अभवन् इत्यस्ति प्राचीनसंस्कृतिः रक्षणे ऐतिह्यपरम्परा। अत्र तावत् मुख्यं विषयम् अधिकृत्य यः शब्दः प्रयुक्तः भारतीयसंस्कृतिः इति। परं भारतीयसंस्कृतिः नाम न कश्चित् एका वस्तु अस्ति अथवा साहित्यमस्ति। भारतीयसंस्कृतिः अयं शब्दः समूहवाचकः अस्ति। अस्मिन् शब्दे चतुर्वेदाः, धर्मशास्त्राणि, विविधाः स्मृतयः, धर्मग्रन्थाः, सूत्रभाष्याणि, रामायण महाभारत भागवतादीनि तथैव योगशास्त्रम्, आयुर्वेदः, गान्धर्वविद्याः, कृषिविज्ञानम् इत्यादयः बहवः विषयाः तस्मिन् अन्तर्भूताः। एतत् सर्वं मिलित्यैव भारतीयसंस्कृतिः इति शब्देन व्यवहार्यते, उच्चार्यते च। यथा सर्वं खल्विदं ब्रह्म अयमेव ईश्वरः इति ईश्वरस्य दर्शनम् अंगुल्या यथा न कर्तुं शक्यते, तथैव भारतीयसंस्कृतिः नाम एका वस्तु, एकं साहित्यम् इति अंगुलीदर्शनेन कर्तुं नैव शक्यते। परं तत्र यथा नेति नेति शब्देन नकारार्थेन ईश्वरस्य स्वरूपं, ब्रह्मणः स्वरूपं निर्दिश्यते, तथैव भारतीयसंस्कृतेः अर्थः ज्ञातुं नकारार्थशब्देन एव ज्ञातुं शक्यते। यथा संस्कारहीनत्वम्, अशिक्षितत्वं, तथा
वर्धापनमहोत्सवे दीपशमनं वैवाहोत्सवे पादत्राणसहितं तिष्ठद्भोजनम् असत्यभाषणम् अपेयपानम् इत्यादयः यथा नैषा संस्कृतिः इति वक्तुं शक्यते। यद्यद् असभ्यवर्तनम् आचरणं स्थानैव संस्कृतिः सा पाश्चात्य इति उच्यते। तथैव अत्रापि भारतीया संस्कृतिः नाम एकस्य वस्तुनः निर्देशः न भवति। भारतीय संस्कृतौ पूतत्वं पावित्र्यं सात्विकाचरणं आश्रमधर्मपालनं चतुर्विध पुरुषार्थाः ज्ञान कर्म भक्ति समुच्चयः गुरुशिष्य संबंधः सत्यम अहिंसा उपासना आत्मनिष्ठा शास्त्रनिष्ठा गुरुनिष्ठा मूर्ति पूजा अवतार कल्पना ईश्वर निष्ठा जन्म मृत्यु इत्यादयः विषयाः भारतीय संस्कृतौ समाविष्टाः दृश्यन्ते। अत्र प्राचीन संस्कृति कीदृशी आधुनिकी संस्कृति कीदृशी इत्यस्मिन् विषये मया एकः श्लोकः रचितः, अवधानतया शृण्वन्तु। प्राचीन संस्कृतिः आद्या संस्कृतिः, आधुनिकी संस्कृतिः अद्य संस्कृतिः। सोदाहरणरूपेण अस्मिन् श्लोके मया रचितम्। उपभुक्तन्तु यद्वस्तु त्यक्तव्यम् अद्य संस्कृतिः। पुनः शृण्वन्तु। उपभुक्तन्तु यद्वस्तु त्यक्तव्यम् अद्य संस्कृतिः। यूज एंड थ्रो। ऊढोपभुक्ता नारी तु न त्याज्यम् आद्य संस्कृतिः। अनयोः संस्कृत्योः भेदः मया अत्र श्लोके प्रदर्शितः। संस्कृतिः यत्र यत्र भवति, यस्मिन् यस्मिन् देशे भवन्ति अनेकाः देशाः अनेकाः संस्कृतयः आचारविचारसम्पन्नाः भवन्ति। परं ये परिवर्तनशीले अस्मिन् जगति पाखंड विचार अभिभूतेषु देशेषु आततायिनां बुद्धिभ्रष्टानां अविवेकेन विविध देशस्थाः भाषा संस्कृतयः तैः नाशिताः। तत्रस्थाः जनाः अत्याचारेण पीडिताः घातिताश्च। यथा अन्यत्र तथैव अत्रापि भारतदेशे ये अन्यदेशीयाः राज्यकर्तारः आततायिनः आतंकवादिनः सन्ति, तेषु प्रधानाः यावनाः क्रैस्तवाः क्रूराः ब्रिटिश शासकाः एते सर्वे भारतस्य वैभवं दृष्ट्वा लौकिकं दृष्ट्वा मुग्धाः भूताः अत्र आगत्य भारतीय संस्कृतेः नाशार्थं प्रवृत्ताः। अत्रत्यः परःकोटयो मूर्तयोः भञ्जिताः, ग्रन्थालयेषु राशीकृतानि वेदादिपुस्तकानि प्रज्वालितानि, स्त्रीणां बालानां वृद्धानां
केशाकर्षणैः अत्याचारैः ताः भ्रष्टाः नष्टाः च कृताः। असंख्यानि मंदिराणि भूमिसात् कृतानि तैः। एवं वेद स्त्री बाल मंदिर नदी दुर्ग सरः प्रवाह पर्यटन स्थलानि विविधानि संत सताम ये आश्रमाः ऋषीणाम् आश्रमाः तेपि स्वपराक्रमेण भस्मसात् कृताः तैः। एतादृश यतोहि तेषां विषयः एव यस्य संस्कृतिः नश्यते तत्र मनुष्योपि जीवितुं न प्रभवति। एतादृश संस्कृति नाम तत्रस्था देशीया प्राणसञ्जीविका संस्कृतिः भवति। तत्रैव तेषाम् आघातः परकीयानाम्। एतादृश संस्कृतिनाशकार्याणि यथा शिवाजी महाराज शासनात् पूर्वं यथा आसन् सर्वे जानन्ति एव ऐतिह्यम् एतत्, तथैव अधुनापि तथाविधकार्येषु न्यूनता तु नैव, अपि तु ततो अधिकमेव। अत्र हिंदू संस्कृति नाशार्थं सर्वे आतंकवादिनः विरोधिनः दुष्टाः खलाः अत्र कटिबद्धाः सन्ति। एतेषां नाशार्थं चाणक्येन उक्तं खलानां कंटकानां च विविधैव प्रतिक्रिया उपानन मुखभंगो वा दूरतो वा विसर्जनम्। तेषां नाशः कर्तव्यः। केन साधनेन कर्तव्यः? तेषां विरोधः कथं कर्तव्यः? ते तु बलशालिनः आतंकवादिनः आततायिनः बलशालिनः संघटिताः। तेषां विरोधः तु अशक्यं न, परं दुर्लभतरं दुस्साहसं भवति। अस्माकं भारतदेशे अधुना भौतिकापद्भ्यो यथा जनाः भीताः तथैव विरुद्धशासकेभ्यो अपि विरोधिनः निन्दकेभ्यो अपि वयं भारतीयाः भीताः दृश्यन्ते। सबलोपि दुर्बलवत् आचरति, बुद्धिमन्तोपि मतिमन्दैव तिष्ठति, बलशालिनोपि हतबल इव अधुना दृश्यते। आततायिनाम् आक्रमणम् अधुना भारतीय वैदिक संस्कृतिषु बलवत्तरं दरीदृश्यते। अहो करालः एषः कालः। अत एव उच्यते अस्मिन् अवसरे भारतीय संस्कृति संरक्षणे बहवः वीराः लोकहितवादिनः समाजसेवकाः क्रांतिकारकाः नेतारः वीरपुरुषाः तैः सह विरोधं कृत्वा आत्मबलिदानम् अपि कृताः इति इतिहासे दृश्यते। अधुना अस्माकं समीपे
वयं संस्कृतज्ञाः अतः अस्मिन् अवसरे भारतीयसंस्कृतिसंरक्षणे संस्कृतस्य कीदृशं बलम् उपकरोति तस्य चिन्तनम् आवश्यकं। तद् अनुरोधेन अहं मम विचारान् अत्र उपस्थापयामि। कठिनः एषः विषयः, परं न अशक्यः। मया केचित् उपायाः निर्णीताः उद्धृताश्च मनसि संकल्प्य तेव सन्ति वा न वा श्रोतारः चिन्तयन्तु, आलोचयन्तु। प्रथमं तावत् अत्र अवधेयम् अस्माकं भारतीयसंस्कृतेः बलस्थानानि कानि, दुर्बलस्थानानि कानि, एतद् दृष्ट्वा तदनुसारेण एव उपायानां चिन्तनं कर्तव्यम् इति मम विचारः। यतोहि बलस्थानानां प्रभावेण एव संस्कृतिविरोधिनां बलं मनः शक्तिः शरीरम् अवरोद्धुं शक्यते। प्रथमं तावत् बलस्थानानि कानि तानि अनुक्रमेण मया उच्यते। दुर्बलस्थानानां न्यूनतां दृष्ट्वा तत्र सबलीकरणं कर्तव्यं। विविध आधुनिकयन्त्रतन्त्रसाधनैः स्वसामर्थ्यवर्धनम् एवं अन्यानि अपि बहूनि सबलीकरणसाधनानि संस्कृतज्ञैः उपयोक्तव्यानि। वैदिकसंस्कृतिः भवतु लौकिकी संस्कृतिः वा भवतु, तेषां संरक्षणम् अस्माकं कर्तव्यं भवति संस्कृतज्ञानां कृते। वयं गुरुकुले अधीताः छात्राः तत्रत्य शिक्षणं तावत् शारीरिकं बलं, मनसः बलं, आत्मनः बलं कथं साधयितव्यम् इति अस्माकं गुरवः मार्गदर्शिताः तस्मिन् विषये। तदेव किञ्चित् अत्र उदाहरणरूपेण अहं प्रदर्शयामि। यथा चतुर्वेदानाम् अध्यापकाः वैदिकाः वेदज्ञाः, तेषामपि किञ्चित् कर्तव्यं भवति। अधुना तु सर्वत्र प्रदेशे, प्रान्ते, राष्ट्रे, विदेशे अपि गुरुकुले आश्रमेषु चतुर्णां वेदानाम् अध्यापनम् अध्ययनं भवति। तत्र अनुदानमपि लभ्यते। बहवः छात्राः वेदज्ञाः वैदिकाः अभवन्, परं केवलम् अध्ययनं कृत्वा एव तेषाम् उत्तरदायित्वं न समाप्तं भवति, अपि तु तैः वैदिकैः वेदज्ञैः वेदोक्त
शत्रुप्रतिकारक मंत्रशक्तेः सिद्धिद्वारा जप तप यज्ञादि प्रयोगैः आत्मबलं तेजोबलं तपोबलंच साधयित्वा यदा यदा प्रसंगः भवति तदा तदा तस्य उपयोगः तत्र कर्तव्यं भवति। तथैव कुत्रचित् गुरुकुले विविधानि गुरुकुलानि सन्ति। केवलं संस्कृतस्य एव वेदस्य एव अध्यापनं तत्र भवति इति न, वार्करी सम्प्रदायस्य अपि गुरुकुलं भवति, संकीर्तनशालाः अपि भवन्ति। वीराणां सैनिकानां शिक्षणं यत्र भवति तादृशमपि गुरुकुलं भवति। तादृशे गुरुकुले अश्वारोहणं पर्वतारोहणं धनुर्विद्यायाः प्रशिक्षणम् अधुना बहवः युवकाः युवत्यः चापि महता साहसेन कुर्वन्ति, तत्र प्रावीण्यमपि अधिगच्छन्ति। ते पूर्णाभ्यासानन्तरं यत् शास्त्रज्ञानं कृत्वा शस्त्रज्ञानमपि आत्मसात् कर्तव्यम्। तेन इदं शास्त्रम् इदं शस्त्रं द्वयोः अपि उपयोगः शत्रुभिः सह संस्कृतिघातकैः सह उपयोगः कर्तुं शक्यते। अन्यच्च तृतीयं गायत्री मृत्युंजय जपानुष्ठानद्वारा वाक्सिद्धिः कर्तव्या भवति। ग्रहणपर्वकाले नद्याः तीरे आश्रमे गुहेषु ये ऋषयः पूर्वं सहस्राधिकवर्षाणि यावत् जपं तपः कृत्वा आत्मसिद्धिम् आत्मसाक्षात्कारं प्रकुर्वन्ति स्म, तेन प्रसंगे सति शत्रोः भौतिकशत्रुः अपि भवतु आध्यात्मिकशत्रुः अपि भवतु दैविकशत्रुः अपि भवतु, तेषां प्रतिकारः एते ऋषयः स्वसामर्थ्येन तपसा कुर्वन्ति स्म। यदा एकेन एव ऋषिणा यज्ञयागादिकं कृत्वा शत्रुभिः सह योद्धुं न शक्यते, रामायणे तावत् वयं पश्यामः। विश्वामित्रेण यज्ञसंरक्षणार्थं रामलक्ष्मणौ दशरथाय याचितौ। किमर्थं? यतोहि एकस्मिन्नेव क्षणे यज्ञादिकमपि भवितव्यं, शत्रोः अपि नाशः भवितव्यः। अतः क्षत्रियाणां साहाय्यम् आवश्यकम् इति कृत्वा विश्वामित्रेण रामलक्ष्मणाभ्यां सहितौ ताभ्यां शस्त्राणि शास्त्राणि शिक्षयित्वा स्वयज्ञरक्षणं कृतं शत्रुभ्यः। एतादृशी प्रतिकारशक्तिः स्वसामर्थ्येन गायत्रीजपेन च भवति। विविध व्याधि आदि महामारी दीनामिव अधुना यथा बहवः द्विजाः ऋत्विजाः साधकाः
सज्जनाः युवत्यः युवकाः कार्यकर्तारः सर्वे अपि आधुनिकीं महामारीं नाशयितुं विविध धार्मिक उपक्रमाः शत्रुनाशं कर्तुं विविधाः उपायाः अधुना कृताः दृश्यन्ते। यथा चातुर्मासः भवति तथापि कोरोनायाः अपि चातुर्मासः अभवत्। चैत्रवैशाखमास एतत् चतुष्टयं कोरोना चातुर्मास इति अहं वदामि। तत्रापि बहवः चातुर्मास्ये कर्तव्यानि बहूनि साधनानि जपतपसाधनानि सर्वैः कृतानि दृश्यन्ते। अन्यच्च वयं ब्राह्मणाः, ब्राह्मणशब्दस्य अर्थः ब्रह्म जानाति इति न भवति। ब्रह्म कर्म करोति सः ब्राह्मणः। अतः वयं प्रतिदिनं नित्य नैमित्तिक दैविक आह्निक ब्रह्मकर्माणि यथा स्वीय ज्ञाताज्ञात पापकर्मणां शमनाय प्रतिदिनं प्रायश्चित्तं कुर्मः, ब्रह्मार्पणं कुर्मः। तथैव शत्रुनाशाय अपि सर्वेषाम् अविरोधेन प्राप्तशत्रोः नाशनार्थं शत्रोः अपि दुर्बुद्धिः नाशयतु। तेषां पाप अपनोदद्वारा तेषु सद्बुद्धिं निर्मातुं तेभ्यः ईशसेवायै प्रवर्तितव्यम् इत्यपि अस्ति संरक्षणोपायः। दुष्टानां दुष्टबुद्धिः यदि नश्यति तदा ते विरोधं नैव कुर्वन्ति इति सर्वेषाम् अनुभवः एव विद्यते। तथैव वयं संस्कृतज्ञाः पंडिताः सन्ति, संशोधकाः सन्ति, संस्कृति विषये मर्मज्ञाः सन्ति, वैज्ञानिकाः सन्ति, समाजप्रबोधकाः सन्ति। एते सर्वे संघटितरीत्या समाजविघातकशक्तिं प्रतिरोद्धुम् इति संघटनात्मिका प्रतिकारशक्तिः निर्मीयते, आंदोलनरूपेण प्रदर्श्यते। समाजेषु भारतीय संस्कृतिं तस्य रक्षणं, तस्य संवर्धनं, तस्य प्रबोधनम् इत्यादि द्वारा ते विद्वांसः परामर्शकः भवेयुः इति मम विज्ञापना। वेदे अपि शान्तिपाठे उक्तं सन्देशः उपनिषदामस्ति। सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। भो एते विरोधिनः सन्ति, तेभ्यः वक्तव्यम्, अरे यथा मया गुरुकुले शिक्षणं कृतं, त्वयापि शालायां शिक्षणं कृतं,
उभौ अपि छात्रौ, अतः उभयोः सह न ववतु, उभयोः रक्षणम् उभौ एव कर्तव्यं, न अन्यः कर्तुं शक्यते। उभयोः कष्टेन अन्नप्राप्तिः धनप्राप्तिः उभौ एव कर्तव्यं, न अन्यः कर्तुं शक्यते। यतः अस्माकं यत् शिक्षणमस्ति तत् तेजस्वी भवतु, प्रभावदर्शी भवतु, येन प्रभावेण धनं धान्यम् आरोग्यं लभ्यते, तादृशी आवां श्रमयोजना कर्तव्या। परस्परद्वेषः मा भवतु इति विरोधिभिः सह समेत्य एतादृश उपनिषत् सन्देशः अपि तेभ्यः ज्ञातव्यः इति मम विचारः। षष्ठो उपायः। ये च संस्कृतभाषा अनभिज्ञः सन्ति तथापि भारतीय संस्कृति अथवा संस्कृत विषये ते हितचिन्तकाः बद्धादराः संस्कृतस्य कृते संस्कृतेः रक्षणार्थं साहाय्यभूतं यद्धनं बलं शक्तिः श्रमः इत्यादि विविध साहाय्यं कर्तुम् इच्छुकाः तादृशः उद्योजकाः अपि सन्ति, व्यापारिणः अपि सन्ति, कर्मचारिणः अपि सन्ति। ते सर्वे अपि अस्मिन् संस्कृतिरक्षणे अस्माकं संस्कृतज्ञानां साहाय्यभूताः भवन्ति। अतः आबाल स्त्री पुरुषाः युवकाः अस्माकं संस्कृतिं रक्षितुम् अस्मत्साहाय्यरूपेण ते अपि रक्षितुं समर्थाः इति मम मतम्। एवमेव सप्तमः उपायः। संस्कृतवाङ्मयलेखकैः अस्मत्सदृशैः कविभिः तज्ञैः सारस्वतैः संस्कृति रक्षणाय संवर्धनाय याः उपायाः लेखनी द्वारा काव्य द्वारा लेख द्वारा संस्कृत माध्यमेन साहित्य निर्मितिः कर्तव्या इति ममैव मतमस्ति। तेन किं भवति, लोकजागृतिः भवति। कः कं हन्ति, कः कस्य द्वेषं करोति, कः कस्य शत्रुः अस्ति, पुरुषो वा स्त्री वा भवतु, तेषां विषये प्रतिकाररूपेण सारस्वतैः साहित्यैः कविभिः स्वस्वसाहित्ये लेखाः काव्यानि विडम्बनात्मकानि वा भवतु प्रकाशयितव्याः। अष्टमः उपायः। एवं अथापि अस्माकं भारतीयसंस्कृतेः रक्षणं कर्तुं वयं हतबलाः अस्माकमपि ये संरक्षणोपायाः तेषामपि प्रतिकारशक्तेः दुष्टानाम् अधिकं बलं भवति। तत्र किं कर्तुं शक्यते?
तत्रापि मम एकः उपायः अस्ति। तदा संस्कृतज्ञैः क्रान्तिकारकैः भवितव्यम्। यथा चाणक्यनीतिः, विदुरनीतिः, शुक्रनीतिः राजनीतिम् अनुसृत्य तत्तत्कालेषु प्राचीन राज्य देश राज्यं देशः राष्ट्रं संकटकाले ग्रस्तं तदा एभिः चाणक्यैः विदुरनीतिना कूटनीतिना सामान्यरूपेण एकः राजा उपस्थापितः सिंहासने प्रतिष्ठापितः एषः इतिहासः सर्वैः ज्ञायते एव। तादृशकूटनीतिम् अवलम्ब्य भेदनीतिम् अवलम्ब्य ये जनाः शत्रुपक्षमध्ये प्रविष्टाः, कस्मात् प्रविष्टाः? तेषां दैनिक उदरनिर्वाहः न अभवत्, हतबलाः, विनाश्रयाः, दीनाः, असहायाः, ते एतादृश संघटित दुष्टशक्ति संघेषु प्रविष्टाः उदरं भरणाय। अत्र तावत् अस्माभिः कूटनीतिद्वारा ये जनाः असहायाः, अनाश्रिताः, शत्रुपक्षेषु सम्मिलिताः, तेभ्यः भेदनीतिद्वारा साम दान भेद छेद नीति द्वारा आत्मसात् कर्तव्याः। तेन एव किं भवति? शत्रुबलं किञ्चित् क्षीणबलं भवति। तेनापि संस्कृतिरक्षणे साहाय्यं भवति। अन्ते मया द्वितीयः उपायः कस्य बलशालिनः उपायः एते सर्वे, परं दुर्बल उपायः अपि अस्ति। कीदृशः? अस्माकम् अतीव दुर्बलस्थानकवासिनः संस्कृतज्ञाः भवन्ति। यथा सज्जनाः भवन्ति तथा दुष्टाः अपि भवन्ति। भर्तृहरिणा शतकत्रयारम्भे ग्रन्थारम्भे उक्तं, बोद्धारो मत्सरग्रस्ताः प्रभवस्मयदूषिताः अबोधोपहताश्चान्ये जीर्णमङ्गे सुभाषितम्। सर्वे अपि पंडिताः न भवन्ति, पंडितखण्डिताः अपि भवन्ति एव। पिंडे पिंडे मतिर्भिन्ना इति उक्त्यनुसारेण ये विद्वांसाः स्वविद्वत्तया अहं मन्यमानाः सर्वत्र स्वप्रौढोक्तिम् अभिकाङ्क्षिणः मान सन्मान गौरव स्थलेषु अग्रेसराः अल्पज्ञत्वेपि बहुज्ञत्वं मन्यमानाः संस्कृतज्ञाः एते किं कुर्वन्ति? अन्य मार्गद्वारा, अपमार्गद्वारा, आधुनिके राजद्वारे विविध विरोधिनां सभासु पाश्चात्य संस्कृतेः गुणगौरवं भारतीय संस्कृतिं तिरस्कृतवन्तः दृश्यन्ते इति निश्चप्रचम्। ते कथं सन्ति?
स्वमात्रन्नं स्वकीयं धनं सुखं भुक्त्वापि भारते स्थित्वापि तामेव निन्दितवन्तः सन्तः इति कीदृशाः मातृहत्याम् एव कुर्वन्ति इत्यहं मन्ये। अतः अहं वदामि, संस्कृतं ये न जानन्ति, संस्कृतं ये न जानन्ति ते न जानन्ति मातरम्। पुनः एकदा वदामि, संस्कृतं ये न जानन्ति ते न जानन्ति मातरम्, संस्कृतिं ये न जानन्ति, संस्कृतिं ये न जानन्ति ते न जानन्ति भारतम्। अतः अस्य विषयस्य समर्थनम् अन्ते कृत्वा अहं विरमामि। संस्कृतिर्जीवनं येषां, संस्कृतिं जीवनं येषां, येषां माता च भारती, संस्कृतिं जीवनं येषां, येषां माता च भारती, समर्थास्ते भवन्त्येव संस्कारैः संस्कृताः कृताः, समर्थास्ते भवन्त्येव संस्कारैः संस्कृताः कृताः। अस्मिन् व्याख्याने केचित् श्लोकाः मया स्वयं रचिताः, विडम्बनात्मकाः। एकं श्लोकम् उक्त्वा अहं विरमामि। संस्कृतं कदा केन शिक्षितव्यं? केयूरापि विभूषयन्ति मनुजं, केयूरापि विभूषयन्ति मनुजं, हारा हि चन्द्रोज्ज्वलाः, सुस्नानं सुविलेपनं सुवसनं सालङ्कृता मूर्धजाः, बाह्याङ्गं समलङ्करोति मनुजम्, अन्तर्मनो संस्कृतं। संस्कारान् यदि वाञ्छसि प्रियसखे तत्संस्कृतं सेव्यताम् इत्यलम्।